ओम आपुष्टामयोगवस्त्राण ऊर्जे ददातना महेरिणा इतिक्षुषे यो पश्यपतमौरतस्य बाजे देगणः कुशतेरिव मातरः तस्मारङ्गमामवो यक्षया यजन्यत आपो जनयता जनः अनादिशाश्वतं शान्तं चैतन्यं चित्स्वरूपः चिदन्नं वृषभाकारं चित्तत्वं लिङ्गधारणः कुङ्कुमं काञ्चनं दिव्यां कामन्यां कामदम्भव कुङ्कुमेनाच्युतक्षम्भो अदक्षाञ्चं प्रयच्छ मे हरिद्रावेत संयुक्तं सर्वाभरणभूषिता सर्वालङ्कारमुख्याये देवत्वं प्रतिरुक्यताम् तुरीयमणसम्बोधं नानागुणसमन्विता आनन्दसौरभं विष्णुं रुक्यतामिदमुत्तमा योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमावान् अवां पुष्पवान् प्रजावान् पशुमान् भवते।